ஸ்ரீ நரசிம்ம அவதாரம் ஸ்ரீமன்னாராயணீயம் 25வது தசகம். ஸ்ரீ நரசிம்ம அவதாரம் ஸ்ரீமன்னாராயணீயம் 25வது தசகம். स्तम्भे कट्टयतो हिरण्यकशिपो कर्णौ समाचूर्णयन् नागूर्णं जगदण्डकुण्डहुकरो घोरस्तवाभूत्रवः श्रुत्वायं किल तैद्यराजहृते पूर्वं गदाप्यश्रुतं कम्बः कश्चन सम्पपात सलितो वियम्बोजपूर्विष्टरात्। स्तम्भे कट्टयतो हिरण्यकशिपोः कर्णौ समाचूर्णयन् नागूर्णं जगदण्डकुण्डकुहरो घोरस्तवभूत्रवः श्रुत्वायं किल तैत्यराजहृतये पूर्वं गदाभ्यश्रुतं कम्बः कश्चन सम्पपाद सलितो वियम्बोजपूर्विष्टरात्। सलितोऽपि अम्बोजपूर्विष्टरात् दैत्ये दिक्षु विसृष्टचक्षुषी महासम्प्रपिणी स्तम्भतः सम्पूतं न मृगात्मकं न मनुजाकारं वभुस्ते विभो किं किं भीषणं एतत्पुतमिति व्युत्क्रान्तसित्ते सुरे विस्फूर्जत्तवलोग्ररोम धवलोग्ररोम विकसद्वर्ष्मा समाजृम्भताः। दैत्ये दिक्षु विसृष्टचक्षुषी महासम्भ्रमिणी स्तम्भतः सम्पूतं न मृगात्मकं न मनुजाकारं वपुस्ते विभो किं किं भीष्णं येद तत्पुदमिति व्युत्प्रान्तसिक्तसूरे किं किं भीष्णं एतत्पुतमिति किं किं भीषणं येद तत्पुतमिति किं किं भीष्णं येत तत्पुदमिति व्युत्क्रान्तसित्तसूरे विस्फूर्जत्तवळक्रोरोम विकसद्वर्ष्मा समाजृम्भताः। व्युत्क्रान्तचित्तसूरे विस्फूर्जद्धवलोग्ररोम विकसद्वर्ष्मा समाजृम्भताः। तप्तस्वर्णस्वर्णकूर्णतति वृक्षाक्षं षडाकेसर प्रोत्कम्बप्रनिगुम्बिताम्बरमहो जीयातवेतं वभुः व्याप्तव्याप्तमहातरिस कमुखं कट्कोग्रवल्कन्महा जह्वा निर्गमत् दृश्यमान सुमहादंष्ट्रायुकोट्टामरं तप्तस्वर्णस्वर्णकूर्णतति रुचाक्षं सटाकेसर प्रोत्कम्बप्रनिकुम्बिताम्बरमहो जीयात्तवेतं वभुः व्याप्तव्याप्तमहातरी सकमुखं कट्कोक्रबल्कन्महा जिह्वा निर्मगत् दृश्यमान समाहदंष्ट्रायुकोट्टामरं सुमाहादंष्ट्रायुकोट्टामरम् उत्सर्पद्बलिभङ्गभीषणनुकं ह्रस्वस्तवीयस्तर ग्रीवं पीवरदोषतोत्कतनक कृम्राश्चुधोरुल्पणं व्योमोल्लङ्घिकनाकनोपम कनप्रत्वाननिर्धावित स्पर्धालुप्रकरं नमामि भवतः तन्नारसिंहं वभुः। भवतः। भवतः नारसिंहं वभुः। उत्सर्पत्वलिपङ्गभीषणनुहं हरस्वस्तवीयस्तर ग्रीवं पीवरदोषसदोत्कथनक घ्रूरां सुदूरोल्पणं व्योमोल्लङ्घिकनाकनोपम कनप्रतवाननिर्धावित स्पर्धालुप्रकरं नमामि भवतः तन्नारसिंहं वभुः। नूनं विष्णुरयं निहन्म्य मुमिति प्राम्यत्कथाभीक्षणं दैत्येन्द्रं समुपात्रवन्त अंशुताहातोर्भ्यां पृथुभ्याममुं वीरो निर्गलितोत खड्गफलके कृष्णन् विचित्रश्रमान् व्यावृण्वन् पुनरापपाद भुवनक्रासेत् यतं त्वमहो। नूनं विष्णुरयं निहन्म्य मुमुति प्राम्यत्कथाभीक्षणं दैत्येन्द्रं समुपात्रवन्तम् अत्सुदाहादोर्भ्यां पृथुभ्याममुं वीरो निर्गलितोत खड्गफलके कृष्णन् विचित्रश्रमान् व्यावृण्वन् पुनरापपात भुवनक्रोशात्यतं त्वामहो भुवनक्रासोत्यतं त्वामहो। भ्राम्यन्तं दिदिचातमं पुनरपि प्रोत्गृह्य दोर्भ्यां जवात् द्वारे तोरुयुगे निपात्य नगरान् विद्यकायवशो भुवि निर्पिन्दन् अधिगर्भनिर्भर कळत्रक्ताम्बुपत्तोत्सवं पायं पायं मुदैरयो बहु जगत्संहारि सिंहारवान्। भ्राम्यन्तं तिथिचातमं पुनरपि प्रोत्गृह्य दोर्भ्यां जवात् द्वारे तोरुयुगे निपात्य नगरान् व्यक्तकायवशो भुवि निर्भिन्दन्नधिगर्भनिर्भर कळत्रक्ताम्बुपत्तोत्सवं पायं पायं उदैरयो बहु जगत्संहारि सिंहारवान् त्यक्त्वा तं हतमासुरक्त लहरी सुक्तोन्नमद्वर्षमणि प्रत्युत्पत्य समस्तदैत्यपटलीं चागात्यमाने त्वयि प्राम्यद्भूमि विशुम्भिद अम्बुति कुलं व्यालोल शैलोत्करं प्रोत्सर्पत्कशरं शराचर महोदुस्ताम अवस्थां तदौ त्यक्त्वा तं हतमाशुरक्त लहरी सिंक्तोन्नमद्वर्ष्मणि प्रत्युत्पत्य समस्तदैत्य पटलीं शागात्यमाने त्वयि प्राम्यद्भूमि विकम्पिताम्बुति भ्राम्यद्भूमि विकम्पिताम्बुति कुलं व्यालोलशैलोत्करं प्रोत्सर्पत्कचरं चराचर महोदुस्तामावस्थतां ततौ धावन्मांस बबाकराळवपुषं कोरान्द्रमालातरं त्वां मत्ये सपं इत्तरोष मुषितं दुर्वारकुर्वारवम् अप्येतुं न शशाक कोऽपि भुवने दूरे स्थिता भीरवः सर्वे सर्वविरिञ्च वासव मुहाः प्रत्येकमस्तोषद तावन्मांस बबाकराळवपुषं घोरान्द्रमालाधरं त्वां मत्स्ये सवं इत्तरोष त्वामत्ये सबम् इत्तरोषमुषितं दुर्वारकुर्वारवम् अप्येतुं न शशाक गोपी भुवने दूरे स्थिता भीरवः सर्वे सर्वविरिञ्जवासव मुगाः प्रत्येकमस्दोषत भूयोऽप्यशतरोक्षताम्नि भवति ब्रह्माञ्जया बालके प्रह्लादे पदयोर्नमत्यप भये कारुण्यपराकुलः शान्तस्त्वं करमस्य मूर्तिनीं समताः स्तोत्रैरदोद्गायतः तस्यागामदीयोऽपि तेनित वरं लोकाय चानुग्रहं भूयोऽप्यक्षतरोषधाम्नि भवति ब्रह्मान्यया पालके प्रह्लादे पदयोर्नमत्यप भये कारुण्यपराकुलः शान्तस्त्वं करमस्य मूर्तिनीं समदाः स्तोत्रैरदोत्कायतः तस्याकामदीयोऽपि तेनित वरं लोकाय चानुग्रहम् एवं नाडितरौद्रचेष्टित विभो श्रीदापनीयाभित शृन्द्यस्तपुटकीत सर्व महिम्न अत्यन्तसुदाकृते तत्तातृङ्निखिलोत्रं पुनरहो कस्त्वां परो लङ्घयेत् प्रह्लादप्रिये मृत्पुरपते सर्वामयात् पाहि माम् एवं नाडितरौद्रचेष्टित विभो श्रीतापनीयाभित शृण्यन्तस्फुटकीत सर्व अहिम्न महिम्न अत्यन्तसुन्दाकृते तत्तातृङ्निखिलोत्तरं पुनरहो कस्त्वां परो लङ्घयेत् प्रह्लादप्रिये मरुत्पुरपते सर्वामयात् पाहि मां प्रह्लादप्रिये पुरपते सर्वामयात् पाहि मां। Thank you.